श्रीशिवरक्षास्तोत्रम् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरा रातिर् मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांशिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिक हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरा रातिर् मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांशिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिक हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः, भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम्, अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं, शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः, नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाग्धृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत्, स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये, दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः, भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम्, अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं, शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाग्धृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः।
चरणौ करुणा सिंधुः सर्वांगानि सदा शिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत्, स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये, दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करणामेदं कवचं पार्वतीपतेः, भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम्, अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं, शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः, नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः, जिह्वां वागीश्वरः पातु कन्धरांशितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाग्धृक, हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदा शिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत्, स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये, दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करणामेदं कवचं पार्वतीपतेः, भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम्, अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं, शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः, नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः, जिह्वां वागीश्वरः पातु कन्धरांशितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाग्धृक, हृदयं शङ्करः पातु जठरं गिरिजापतिः।
नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागत वत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधुः सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्ध्रिक हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागत वत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधुः सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः
जिह्वां वागीश्वरः पातु कंधराम शिति कंधरः श्रीकंठः पातु मे कंठम स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाग्धृक हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागत वत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधुः सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरा रातिर् मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधराम शिति कंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाग्धृक हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागत वत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधुः सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम्।
शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरा रातिर् मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांशिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्धृक हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधुः सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरा रातिर् मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांशिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्धृक हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधुः सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने
शिवरक्षां यथा दिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरा रातिर् मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां शितिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाग्धृक। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वांगानि सदा शिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये। दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां शितिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाग्धृक। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वांगानि सदा शिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्।
ग्रह भूत पिशाचाद्यास त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी करणौ सर्पविभूषणः घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्धृक हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी करणौ सर्पविभूषणः घ्राणं पातु पुरा रातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाग्धृक हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः
जंघे पातु जगत्कर्ता, गुल्फौ पातु गणाधिपः, चरणौ करुणा सिंधुः, सर्वांगानि सदा शिवः। एतां शिवबलोपेतां रक्षां यः सुकृति पठेत्, स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये, दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः, भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम्, अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं, शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः। गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः, नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरा रातिर् मुखं पातु जगत्पतिः, जिह्वां वागीश्वरः पातु कंधरां शितिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाग्धृक, हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। ऊरुमहेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता, गुल्फौ पातु गणाधिपः, चरणौ करुणा सिंधुः, सर्वांगानि सदा शिवः। एतां शिवबलोपेतां रक्षां यः सुकृति पठेत्, स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये, दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः, भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत। इति श्री याज्ञवल्क्य प्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्।